मार्कण्डयकृतस्तोत्रं रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कालकण्ठं कलामूर्तिं कालाग्निं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं सन्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यप्रदकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणम् नमामि शिरसा देवं किं नो मृत्युः करिष्यति गङ्गाधरं शङ्करं शशिधरं से शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति सत्यं सत्यं वदाम्यहं शिवेशानमहादेवा वामदेव सदा शिवा कल्पायुर्देहि मे पूर्णं यावदायुररोगता ఆర్థిక శుద్ధత దియా త్రిలోచన గౌరీ వ్రతం భార్యాభర్తల అన్యోన్యతకై సుఖశాంతులతో కూడిన పరిపూర్ణ దాంపత్యానికై ఈ వ్రతాన్ని ఆచరిస్తారు ఆ సందర్భంగా ఈ స్తోత్రాన్ని స్థుతిస్తారు